तर्हि तत्र किम् उक्तं लुपि तत्र एतत् सर्वम् अनुवृत्तिः भवति। अहं तदेव वदन् आसम्। अहं न ज्ञातवान् भवतः कनेक्षन् एतत् समाप्तं गतम् इति। अहं वदन्नेव आसम् अत्र। मम नेत्रे निमील्य वदन् आसम्। उद्घाट्य दृष्टवान् तत्र किमपि न दृश्यते स्म। एतद् कनेक्षन् गतम् आसीत्। अहं न जानामि अहं किं किम् उक्तवान् इति। पुनः वदामि। लुप् च इति। तर्हि तत्र तत्र अनुवृत्ति अहम् एतदेव वदन् आसम्। वयम् इदानीं चतुर्थाध्यायस्य तृतीयपादस्य 166 पर्यन्तम् आगतवन्तः। इत्युक्ते इदानीं सः अध्यायः समाप्तिप्रायः अष्टाध्यायी। तत्र एवमस्ति जम्बुवाः फलं जम्बुः। तर्हि जम्बुवाः फलप्रत्ययस्य लुप् लोपः अपि भवति विकल्पेन। लुप् लोपः अपि भवति। लुक् लोपः फले लुक् इत्यनेन भवत्येव। अत्र विशेषतया जम्बूफलस्य जम्बूशब्दात् फलार्थे तत्र किं भवति लुप् लोपः अपि विकल्पेन भवति इत्यर्थः। लुक् लोपः फले लुक् इत्यनेन पूर्वमेव अस्ति। अत्र लुप् लोपः अपि भवति। तर्हि कथं भवति इति पश्यामः। जम्बुवाः फलं जम्बूः। जम्बुवाः फलं जम्बूः। जम्बुवाः फलं जम्बूः इति भवति। तत्र किं भवति फलप्रत्ययस्य तत्र किं जम्बू प्रक्रियां पश्यामः। जम्बू तत्र लुप् लोपः राइट। तर्हि जम्बू इति शब्दः भवति। तत्र यः प्रत्ययः आगतः प्रत्ययः तस्य तु लुक् लोपः भवति। तेन लुपि युक्तवद् व्यक्तिवचने इति फलार्थक जम्बू शब्दस्य तत्र युक्तवद् व्यक्तिवचने इति तत्र जम्बूः इति किं रूपं किमस्ति, किं रूपं प्राप्नोति अत्र जम्बूः इति रूपं प्राप्नोति। अस्तु। जम्बोः फलान्यपि जम्बुवाः फलमित्यर्थः। फलप्रत्ययस्य फलार्थक यः प्रत्ययः भवति तस्य लुपि युक्तवद् युक्तित्वेन विशेषलिङ्गवचने बाधित्वा स्त्रीत्वम् एकवचनं योग्यं च इत्यर्थः। तत्र पूर्वं यदस्ति स्त्रीत्वम् एकवचनं तदेव अत्रापि भवति इति जम्बूः इति। अस्तु। अत्र एकं वार्तिकमस्ति फलपाकशुषाम् उपसंख्यानम् इति। फलपाकशुषाम् इति। फलपाकशुषाम् इति फलं यदा पक्वं भवति तदा शुष्कं भवति इति। फलपाकशुषाम् इति यदा यदा पक्वं भवति शुष्कं भवति। केचन धान्यानि धान्येषु तथा भवति खलु। धान्यं पक्वं भवति इत्युक्ते तत् शुष्कं भवति इत्यर्थः। यदा व्रीहयः पक्वं कदा भवति, यदा पक्वं भवति तदा किं भवति, तत् शुष्कं भवति। तदेव वयं वदामः इदानीं पक्वाः व्रीहयः इति। फलानि तथा न भवति। यदा एपल् तथा न भवति। सेवफलं पक्वं भवति, शुष्कं न भवति। शुष्कं भवति चेत् तत् खादितुं न शक्यते। तर्हि यानि फलानि पाकानि भवन्ति तदा शुष्कानि भवन्ति। तद् यदा व्रीहि मुद्गः धान्यानि सर्वाणि तादृशानि भवन्ति खलु। धान्यानि सर्वाणि पक्वानि इत्युक्ते शुष्कानि भवन्ति इत्यर्थः। तत्र उपसंख्यानम् इति। फलपाकशुषाम् उपसंख्यानम्। तत्र लुप् लोपस्य उपसंख्यानं करणीयम् इत्यर्थः। फलपाकशुषाम् फलपाकेन शुष्यन्ति इति फलपाकशुषः औषधयः सामान्यतः अन्येपि भवन्ति। तद्वाजिभ्यः परस्य फलप्रत्ययस्य
लुप् उपसंख्यानम् इति फले लुक् इत्यस्य अपवादः एषः अत्र लुक् न भवति लुप् भवति अत्र औषधि विशेषः इति उच्यते व्रीह्याख्यानाम् औषधीनां फलानि इत्यर्थः एवं व्रीहयः इत्युक्ते व्रीहि नाम व्रीहि आख्यानम् औषधीनां फलानि इत्यर्थः व्रीहि तत्र गच्छेत् औषधिरूपेण यदा अस्ति आयुर्वेदे व्रीहीनाम् उपयोगः भवति तत्र पंचकर्म इत्यादिकं भवति तत्र कचित् व्रीहि भवति धान्यं तद् यदा ओदनमिव तद् कृत्वा तदेक वस्त्रे स्थापयित्वा तदेकं तेन एवं कृति वस्त्रे स्थापयित्वा तद् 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 तैले स्थापयित्वा शरीरे मर्दनं करोति तद् पंचकर्म चिकित्सायाम् अस्ति तत्र तस्य कृते यद् धान्यम् उपयुज्यते तस्य व्रीहि इत्युच्यते तत्र तदेव तत्र व्रीहि इति अत्र सामान्य व्रीहि नास्ति अतः ओदनम् इति अर्थेन तर्हि व्रीह्याख्यानाम् औषधीनां फलानि इत्यर्थः तत्र व्रीहयः इति व्रीहि अण् बिल्वादिगणे अयं शब्दः भवति व्रीहि बिल्वादिगणे तर्हि बिल्वादिभ्यो अण् इति सूत्रेण तत्र अण् प्रत्ययः भवति व्रीहि अण् तस्य अण् प्रत्ययस्य फलपागशुषाम् उपसंख्यानम् इति वार्तिकेन लुप् लोपः भवति तदनन्तरं पुनः तर्हि लुप् लोपः भवति चेत् लुपि युक्तवत् व्यक्तिवचने इति लुपि युक्तवत् व्यक्तिवचने इति किं भवति तत्र विशिष्य लिङ्गवचनता न भवति प्रकृतेः समानं लिङ्गवचनानि भवन्ति इत्युक्ते तत्र स्त्रीलिङ्गं भवति तदनन्तरं बहुवचनं भवति तर्हि व्रीहयः इति रूपं भवति व्रीहि व्रीह्यौ व्रीहयः इति तत्र पुष्पमूलेषु बहुलम् इति अग्रिमं वार्तिकं द्वित्रिवार्तिकानि सन्ति अत्र पुष्पमूलेषु बहुलं पुष्पम् अनन्तरं मूलम् इति विकारावयव प्रत्ययस्य लुप् स्यात् इति शेषः कस्य कस्य पुष्प अनन्तरं मूलमिति यदा पुष्पमिति मूलमिति पुष्पशब्द पुष्पम् अनन्तरं मूलम् अर्थेषु मूलं नाम मूलं यदा जड मूलम् इति ततः तस्य विकारावयवार्थक प्रत्ययस्य किं भवति तत्र प्रत्ययस्य प्रायः लुप् लोपः भवति बहुलमस्ति खलु पुष्पमूलेषु बहुलं प्रायः भवति सर्वदा भवितव्यम् इति नास्ति कुत्रचित् भवति कुत्रचित् न भवति मल्लिकायाः पुष्पं मल्लिका इति अस्ति खलु मल्लिका नाम किमस्ति मल्लिका नाम मल्लिका भवति अन्यत् किं भवति मल्लिका नाम मोगरा पुष्प ऐसे लिखा सत्यं कुन्द पुष्पाणि तदेव मल्लिका कुन्द पुष्पमस्ति खलु कुन्द पुष्पमिति मल्लिका इत्युक्ते कुन्द इत्युक्ते मल्लिका अभवत् याः कुन्देन्दु तुषारहारधवला इति जानाति खलु तर्हि कुन्दपुष्पमस्ति कुन्दपुष्पाणाम् इव यस्य दन्ताः भवन्ति या कुन्देन्दु तदा प्रयोगः अस्ति भिन्न या कुन्देन्दु तुषारहारधवला इति भिन्नप्रयोगः कुन्दशब्दः बहु प्रसिद्धः नन्दानामपि विशेषणार्थं कुन्द इति तस्य प्रयोगः भवति मल्लिका अस्तु
तर्हि मल्लिका शब्दात् किं भवति? मल्लिका शब्दात् मल्लिकायाः पुष्पम् इत्यर्थे तत्र प्रत्ययः भवति, अण् प्रत्ययः भवति। तस्य अण् प्रत्ययस्य अत्र अनेन वार्तिकेन बहुलं किं भवति? लुप् लोपः भवति। लुप् लोपः भवति चेत् मल्लिका इति भवति। अनन्तरं मल्लिका इत्येव। तर्हि तस्य पुष्पमपि मल्लिका, अनन्तरं किमस्ति तद् सस्यमपि मल्लिकायाः पुष्पमपि मल्लिका भवति। स्त्रीलिङ्ग लुपि युक्तवत् व्यक्तिवचने इति स्त्रीलिङ्ग एकवचनं मल्लिका। जात्याः पुष्पं जाति। जाति इति एवं जाति इति वृक्षविशेषः। जात्याः पुष्पम् इति किमपि भवति। चम्पा चमेली इत्यादिकं वदति, तादृशं किमपि अस्ति जाति इति। तर्हि तस्य पुष्पं जाति इति तस्य विशेषः। जात्याः पुष्पं किमस्ति? जाति। जात्याः पुष्पमपि जाति भवति इति तदुक्तं। तत्रापि तस्य लोपः भवति, लुक् लोपः भवति इति। अग्रे किमस्ति? तत्र बहुलमिति उक्तं। बहुलमिति उक्तमिति कारणेन सर्वदा भवित्। मूलविषयेपि उदाहरणमस्ति भो। विदार्याः मूलं विदारि। एतद् आयुर्वेदे एकमस्ति विदारि। विदार्यादि अरिष्टम् इति भवति। विदार्यादि आसवं, विदार्यादि आसवादिकं भवति। तत्र विदारि इति कश्चन औषधविशेषः। विदार्याः मूलं विदारि। विदारि इति औषधविशेषः। विदारि तस्याः विदार्याः मूलं तत्र एवं यदा वयं एतद् एवं तस्य मूलं नाम कन्दः भवति। तत् कन्दः भवति। यदा शक्करकन्द इत्यादिकं वयं वदामः खलु, तादृशं तस्य मूले यद् भवति तदुपयुज्य औषधानां निर्माणं कुर्वन्ति। विदार्याः मूलं विदारि इति। तत्रापि एवमेवं प्रत्ययस्य लोपः भवति। तत्र एतेषु त्रिषु अपि अन्यप्रत्ययः अस्ति भो। अन्यप्रत्ययः अस्ति त्रिषु अपि। अनुदात्तादेशः अण् इति उक्तवान्। अनुदात्तादेश इति सूत्रेण अण् प्रत्ययः भवति अत्र त्रिषु। अन्यप्रत्ययः अनुदात्तादेश इति सूत्रेण अन्यप्रत्ययः भवति। तेन तस्य अन्यप्रत्ययस्य अनेन वार्तिकेन किं भवति? लुप् लोपः भवति। अनेन वार्तिकेन लुप् लोपः भवति। अन्यप्रत्ययः अनुदात्तादेश इति अन्यप्रत्ययः अनेन सूत्रेण अनेन वार्तिकेन तस्य लुप् लोपः भवति इति। तस्य लुप् लोपः भवति। तदनन्तरं लुपि युक्तवत् व्यक्तिवचने इति। बहुलग्रहणात् न इह। बहुलग्रहणमस्ति वार्तिके। बहुलग्रहणं नाम किम्? अतः भवन्तः जानन्ति। क्वचित् प्रवृत्ति, क्वचित् अप्रवृत्ति, क्वचित् विभाषा, क्वचित् अन्यदेव। बहुलग्रहणेन पश्यतु, पाटलानि पुष्पाणि तत्र एवं नास्ति। साल्वानि मूलानि तत्रापि एवं नास्ति। अर्थात् तत्र लुप् लोपः नास्ति इत्यर्थः। तत्र लुप् लोपः न भवति बहुलग्रहणेन। तत्र एवमस्ति, पाटलानि पुष्पाणि इति, अन्यथा साल्वानि मूलानि इत्यत्र उभयत्रापि तत्र एकत्र पाटलानि पुष्पाणि इत्यत्र बिल्वादिभ्यो अण् इति अण् प्रत्ययः। साल्वानि मूलानि इत्यत्र अनुदात्तादेरन्येति सूत्रेण अनुदात्तादेश इति सूत्रेण अन्यप्रत्ययः। एतयोः तत्र किं न भवति? अण् प्रत्ययः वा अन्यप्रत्ययः वा तस्य लुप् लोपः न भवति। बाहुलकात् क्वचित् लुक् अपि भवति। बाहुलकात् क्वचित् प्रवृत्ति, क्वचित् अप्रवृत्ति अस्ति खलु। क्वचित् प्रवृत्ति, क्वचित् अप्रवृत्ति, क्वचित् विभाषा, क्वचित् अन्यदेव इति। तेन बाहुलकात् क्वचित् लुक् अपि भवितुमर्हति इति वदति। क्वचित् बाहुलकत्वात् क्वचित् लुक् अपि भवति, लुक् लोपः अपि भवति। लुक् लोपः भवति चेत् किमपि न भवति। तत्र अशोकं, करवीरम् इत्यादि प्रयोगः। अशोकम्, अशोकस्य पुष्पम् इत्यर्थे तत्र अशोकस्य पुष्पं वा करवीरस्य पुष्पं वा
करवीरं नाम बोधा अस्माकं विश्वविद्यालये अस्ति तद् कनेर् तद् कनवेलं करवीरम् इति उच्यते। कनेर् इति तत्र पुष्पमस्ति खलु, कनेर् इति पुष्पं भवति खलु, तद् तस्य संस्कृते किं वदति, करवीरम् इति शब्दः, करवीरम् इति शब्दः। यदा भवन्तः विश्वविद्यालयम् आगच्छन्तु, तत्र ये वृक्षाः भवन्ति, यानि पुष्पाणि सन्ति, भवताम् अहम् एक असैन्मेण्ट् ददामि, भवन्तः सर्वे तेषां वृक्षाणां संस्कृतनामानि, पुष्पाणां संस्कृतनामानि चित्वा मह्यं ददातु, तद् तत्र लेपनं कृत्वा स्थापयामः। अशोकं करवीरम् इति तद्वयम्। अस्तु, बाहुलकात् तत्र उभयत्रापि लुकुलोपः भवति, तेन प्रत्ययस्य लुकुलोपेन यथा पूर्वं रूपं भवति अशोकम् इति। आशोकम् इत्यादिकं न भवति। अशोकम् अनन्तरं करवीरम् इति। अत्र नपुंसकलिङ्गम्। अस्तु, इदं सूत्रमपि पश्यामः। हरीतक्यादिभ्यश्च इति। हरीतक्यादिभ्यश्च भवन्तः निमिषद्वयम् अधिकम् उपविशन्ति चेत् अद्य एतत् प्रकरणं समाप्य ददामि। समाप्तम् एतत्, सूत्रद्वयमेव अवशिष्यते। हरीतक्यादिभ्यश्च गणः अस्ति। हरीतक्यादिगणपठितशब्देभ्यः फलप्रत्ययस्य लुप् लोपः स्यात्। हरीतकी, कोशातकी, नखरञ्जिनी, षष्कण्डी, दाडी, दोडी, श्वेतपागी, अर्जुनपागी, द्राक्षा, काला, ध्वाक्षा, गभीगा, कंठकारिका, पिप्पली, चिंपा, शेभालिका, बहूनि एतादृशशब्दाः भवन्ति। तर्हि एतेभ्यः सर्वेभ्यः शब्देभ्यः यः फलार्थकः प्रत्ययः भवति, तस्य प्रत्ययस्य किं भवति, लुप् स्यात् इति भवति, लुप् लोपः भवति। एष एव अर्थः, तत्र किमपि वक्तव्यं नास्ति। अभवत्। हरीतकी, हरीतक्याः फलानि इत्यर्थे हरीतकी शब्दात् अण् प्रत्ययः। अवयवे च प्राण्योषधिवृक्षेभ्यः इति सूत्रेण तत्र किं भवति, अण् प्रत्ययः भवति। तस्य अण् प्रत्ययस्य अनेन सूत्रेण लुप् लोपः भवति। हरीतक्यादिभ्यश्च इति सूत्रेण लुप् लोपः भवति। तर्हि लुप् लोपः भवति चेत् तद् अग्रे हरीतकम् इति गच्छति, परन्तु लुप् लोपः भवति इति कृत्वा किं भवति, लिङ्गमेव प्रकृतिवत् भवति। तत्र हरीतकी इति स्त्रीलिङ्गं भवति, तेन कारणेन अत्रापि हरीतक्याः फलानि हरीतक्यः इति अत्रापि स्त्रीलिङ्गं भवति। प्रकृतिवत् व्यक्ति लिङ्गवचनं भवति इत्यर्थं लुप्। अन्यथा लुक् भवति चेत् नपुंसकलिङ्गं प्रति गच्छति। अर्थात् हरीतक पुनः सुप्रत्ययामादेशे पूर्वरूपे हरीतकम् इति गच्छति, तत्र तथा न गच्छति। तत्र यदा स्त्रीलिङ्गं तावदेव तत्र वक्तव्यं। हरीतक्याः फलानि हरीतक्यः। कंसीय परशव्ययोर्यञौ लुक्च इति अग्रिमं सूत्रम्। कंसीय परशव्ययोर्यञौ लुक्च। कंसीय शब्दः, परशव्य शब्दः इति शब्दद्वयम्। कंसीय परशव्य इति कंसीय शब्दः यञ्प्रत्ययान्तः, तदनन्तरं अन्य प्रत्ययः, तत्र न छप्रत्ययः, छप्रत्ययः अनन्तरं यत् प्रत्ययः इति कंसशब्दः। कंसशब्दात् छप्रत्यये कंसीय इति शब्दः भवति। छप्रत्ययस्य ई आदेशः, कंसीय शब्दः। परशव्य शब्दः परशु इति शब्दात् यत् प्रत्ययान्तः शब्दः परशव्य। तर्हि अत्र सूत्रार्थः किं भवति, कंसीय परशव्य शब्दाभ्यां कंसीय शब्दः ततः यञ् प्रत्ययः, परशव्यः इति प्रत्ययः शब्दात् अन्य प्रत्ययः च विकारावयवार्थे। परन्तु अत्र कश्चन अपरः अपि नियमः।
तेषां मूलतः शब्दे यः छ प्रत्ययः भवति कंसीय शब्दे परशव्य शब्दे यः यत् प्रत्ययः भवति तयोः द्वयोः प्रत्ययोः लुक् लोपः अपि भवति। तदेव छयतोश्च लुक् इति। छयतोश्च लुक्, छयतोश्च लुक् इत्युक्ते कंसीय शब्दस्य छ प्रत्ययस्य लुक् लोपः, परशव्य शब्दस्य यत् प्रत्ययस्य लुक् लोपः इति छयतोश्च लुक् इति ज्ञातम्। कंसीय शब्दात् विकारावयवार्थे तत्र यञ् प्रत्ययः, परशव्य शब्दात् विकारावयवार्थे अन्य प्रत्ययः, तेन सह कंसीय शब्दे यः छ प्रत्ययः अस्ति कंसाय हितम् इति कंसीयं, तस्य विकारः कांस्यं, परशवे हितं परशव्यं, तस्य विकारः पारशवः इति। पश्यतु तत्र कथं भवति। कांस्यम् इति रूपं पश्यामः। कंसीयस्य विकारः इत्यर्थः। तर्हि मूलशब्दः कंसीयः। तत् कथं निष्पन्नमस्ति। कंसाय हितम् इत्यर्थे, कंसाय हितम् इत्यर्थे कंसीयमिति छ प्रत्ययान्तः शब्दः। तर्हि छ प्रत्ययान्त कंसीय शब्दात् अनेन सूत्रेण किं भवति, यञ् प्रत्ययः भवति। कंसीय यञ्, ञकारस्य इत्, कंसीय य, तेन अनेन सूत्रेणैव तस्य छ प्रत्ययस्य लुक् लोपः अपि भवति। तर्हि छ प्रत्ययस्य लुक् लोपः भवति चेत् किं भवति। कंस इति अवशिष्यते। कंस इति अवशिष्येत। कंस, कंस प्लस किं भवति य, कंस य, आदिवृद्धि, आदिवृद्धि भवति चेत् कांस य कांस्य इति भवति। छ प्रत्ययः इत्युक्ते ईय ततः निर्गच्छति, ईय लुक् भवति। तर्हि कंस य, तदनन्तरं पुनः किं भवति, तत्र आदिवृद्धिः भवति चेत् कांस्य इति रूपं भवति। कांस्य इति रूपं भवति। ज्ञातम्। तर्हि कंसाय हितम् इति कंस शब्द धातु कासा तत्र, ततः तस्य हितम् इति। एवमेवं परशवे हितं परशव्यम् इति रूपं। परशव्यम्, परशव्यम् इति भवति। परशव्यम् इत्यस्य किं भवति प्रक्रिया, परशव्य इति मूलशब्दः। तत्र यत् प्रत्ययस्य लोपः भवति। तर्हि परशव अन्य, परशव परशव अन्य, परशव अन्य इति भवति। परशव अन्य इति स्थिते परशव आदिवृद्धि, पारशव, पारशवः सुप्रत्यय विसर्गे पारशवः इति रूपं भवति। परशु नाम परशुरामस्य परशु, परशु नाम जानन्ति खलु, परशुः नाम कुराड्, परशु, परशुना छिनत्ति जानीमः परशु इति। तर्हि एवं एतावत्पर्यन्तम् अस्य इति तद्धिते चतुर्थस्य तृतीयपादे प्राग्दिव्यतीय प्रकरणं समाप्तम्। इदानीं वयं इत्युक्ते अस्माकं चतुर्थ अध्यायस्य चतुर्थः पादः, तृतीयः पादः समाप्तः। इदानीं चतुर्थाध्यायस्य चतुर्थपादस्य प्रथमसूत्रात् अग्रिमं प्रकरणम् आरभते। प्राग्वहदीय प्रकरणम् इति, प्राग्वहदीय प्रकरणम्। एवम् अस्माभिः चतुर्थाध्यायस्य वा पञ्चमाध्यायपर्यन्तं गन्तव्यं खलु। कियत्पर्यन्तं गन्तव्यम्? पञ्चमपर्यन्तम्। इदानीं चतुर्थाध्यायस्य चतुर्थपादपर्यन्तं वयम् आगतवन्तः। इत्युक्ते इदानीं एतेन सह चतुर्थपादस्य
पादेन सह अयम् इदं तत् समाप्तं भवति पंचम अध्यायपर्यन्तं गन्तव्यमस्ति। अस्तु